Rigveda Samhita, Varuna and the Bonds of Rta. The seventh mandala centers on Varuna, the deity who oversees the hidden and encompassing dimensions of the universe. He maintains the bonds that hold the world together, observing all from his domain in the night sky and the waters. The tone is one of restraint and sobriety, acknowledging human limitations and the potential for error. The lineage seeks restoration to alignment rather than asserting their own faultlessness. Varuna ensures stability by setting boundaries and restraining what might otherwise dissolve into chaos. Alongside him, Mitra sustains the order through agreement, together upholding the structure of the cosmos. Rigveda ಸಂಹಿತ, ಮಹರ್ಷಿ ವಸಿಷ್ಠರ ಆಳ. ಈಗ ದೃಷ್ಟಿಯು ಆಳಕ್ಕೆ ಅವರೋಹಣವಾಗುತ್ತದೆ. ಬ್ರಹ್ಮಾಂಡೀಯ ಕ್ರಮದ ನಿಶ್ಚಲ ಅನಂತ ನೀರುಗಳು, ಅಂದರೆ ವರುಣದೇವನವರ ಪ್ರದೇಶ. ನಾವು ಮಹರ್ಷಿ ವಸಿಷ್ಠರ ಮಂಡಲವನ್ನು ಪ್ರವೇಶಿಸುತ್ತೇವೆ. ಇಲ್ಲಿ ಶಿಸ್ತು ಭಕ್ತಿಯಾಗಿದೆ ಮತ್ತು ಸತ್ಯವು ಏಕೈಕ ಮಾಪನವಾಗಿದೆ. ಇಲ್ಲಿ ಸ್ತೋತ್ರಗಳು ಕೇವಲ ಕ್ರಿಯೆಗೆ ಕರೆಗಳಲ್ಲ, ಬದಲಿಗೆ ಅವು ವಿಶ್ವನಿಯಮದ ಅವಗಾಹನೆಗಳು. ವರುಣದೇವನವರು ಚಂಡಮಾರುತ ಅಥವಾ ಸೂರ್ಯನ ದೇವತೆಯಲ್ಲ, ಬದಲಿಗೆ ಅನಂತದ ಅಧಿಪತಿಗಳು. ನಕ್ಷತ್ರಮಯ ರಾತ್ರಿಯ ಆಡಳಿತಗಾರರು ಇವರು. ಯಾವುದನ್ನೂ ವಂಚಿಸಲಾಗದ ದಿವ್ಯದೃಷ್ಟಿ ಇವರದು. ಇವರ ನೀರುಗಳು ಈ ಭೂಮಿಯವಲ್ಲ, ಅವು ಋತದ ಆದಿಸಾಗರ, ಅಂದರೆ ಎಲ್ಲಾ ಚಲನವೂ ವಿಶ್ರಾಂತಿ ಪಡೆಯುವ ನಿಶ್ಶಬ್ದ ಆಳ. ಮಹರ್ಷಿ ವಸಿಷ್ಠರ ವಾಣಿಯು ಗಾಂಭೀರ್ಯದ ಗೌರವದಾಗಿದೆ. ಇವರು ಪಾಪದ ಬಗ್ಗೆ ಮಾತನಾಡುವಾಗ ಅದನ್ನು ಮನುಷ್ಯನ ವಿರುದ್ಧದ ಅತಿಕ್ರಮಣವಾಗಿಯಲ್ಲ, ಬದಲಿಗೆ ಸತ್ಯದಿಂದ ವಿಚಲನವಾಗಿ, ಅಂದರೆ ಬ್ರಹ್ಮಾಂಡೀಯ ಸಾಮರಸ್ಯದ ನಿಶ್ಚಲ ನೀರುಗಳಲ್ಲಿ ಉಂಟಾದ ಒಂದು ಕಲಕವಾಗಿ ಪರಿಗಣಿಸುತ್ತಾರೆ. ವರುಣದೇವನವರ ಮುಂದೆ ನಿಲ್ಲುವುದು ಎಂದರೆ ಸಂಪೂರ್ಣ ಪ್ರಾಮಾಣಿಕತೆಯಲ್ಲಿ ನಿಲ್ಲುವುದು ಮತ್ತು ಪ್ರತಿ ಗುಪ್ತ ಉದ್ದೇಶವನ್ನು ಇವರ ಆಕಾಶದ ನಕ್ಷತ್ರಗಳಿಂದ ಪ್ರಕಾಶಿಸಲು ಅವಕಾಶ ನೀಡುವುದು ಎಂದರ್ಥ. ವರುಣದೇವನವರ ಜತೆಯಲ್ಲಿ ಮಿತ್ರದೇವನವರು ಪ್ರಕಟವಾಗುತ್ತಾರೆ. ವಿಶ್ವಾಸದ ಬಂಧಗಳನ್ನು ಕಾಯುವ ದಿವ್ಯ ಸ್ನೇಹಿತ ಇವರು. ಇವರು ಆಳವನ್ನು ಪೂರಕವಾಗಿರುವ ಬೆಳಕಾಗಿದ್ದಾರೆ. ಏಕತ್ರವಾಗಿ ಇವರು ಬ್ರಹ್ಮಾಂಡದ ಸಮತೋಲನವನ್ನು ಮೂರ್ತೀಕರಿಸುತ್ತಾರೆ, ದಿವ್ಯ ನಿಯಮ ಮತ್ತು ಪ್ರೀತಿ ಹಾಗೂ ವಿಶಾಲತೆ ಮತ್ತು ಅಂತರಂಗ. ಆಧ್ಯಾತ್ಮಿಕ ಮಟ್ಟದಲ್ಲಿ ಈ ಮಾರ್ಗವು ಬ್ರಹ್ಮಾಂಡೀಯ ಕ್ರಮದ ಆಂತರೀಕರಣವನ್ನು ಸೂಚಿಸುತ್ತದೆ. ಸಾಧಕರು ಮನಸ್ಸಿನ ಮೇಲ್ಮೈಯನ್ನು ನಿಶ್ಚಲಗೊಳಿಸಲು ಮತ್ತು ಸತ್ಯವು ಅಚಲವಾಗಿ ವಾಸಿಸುವ ಆಂತರಿಕ ಆಳಕ್ಕೆ ಇಳಿಯಲು ಕಲಿಯುತ್ತಾರೆ. ಇಲ್ಲಿ ನೈತಿಕತೆಯು ಹೊರಗಿನಿಂದ ಹೇರಲ್ಪಡುವುದಿಲ್ಲ, ಅದು ಅಸ್ತಿತ್ವದ ನಿಶ್ಚಲ ಮತ್ತು ನಕ್ಷತ್ರ ಪ್ರತಿಬಿಂಬಿಸುವ ನೀರುಗಳೊಂದಿಗೆ ಹೊಂದಾಣಿಕೆಯಾಗಿ ಉದ್ಭವಿಸುತ್ತದೆ. ಹೀಗೆ ಈ ಮಾರ್ಗವು ಗಾಢ ಸಮಗ್ರತೆಯದ್ದಾಗುತ್ತದೆ. ಮಹರ್ಷಿ ವಸಿಷ್ಠರು ಬೋಧಿಸುತ್ತಾರೆ, ಆಳವಾದ ಶಿಸ್ತು ಎಂದರೆ ನಕ್ಷತ್ರಗಳನ್ನು ಆಳುವ ನಿಯಮದೊಂದಿಗೆ ಸಾಮರಸ್ಯದಿಂದ ಬದುಕುವುದು, ಅಷ್ಟು ಸ್ಪಷ್ಟ ಮತ್ತು ಅಷ್ಟು ನಿಶ್ಚಲರಾಗುವುದು, ಆ ಶಾಶ್ವತ ಕ್ರಮದ ಪ್ರತಿಬಿಂಬವಾಗುವುದೇ ಜೀವನದ ಗುರಿ. ಆಳವನ್ನು ನೋಡಿರಿ, ಅಲ್ಲಿ ನಿಮ್ಮ ಸ್ವಂತ ಸತ್ಯವು ಪ್ರತಿಬಿಂಬಿತವಾಗಿರುವುದನ್ನು ದರ್ಶಿಸಿರಿ ಮತ್ತು ಬ್ರಹ್ಮಾಂಡವನ್ನು ಹಿಡಿದಿಟ್ಟಿರುವ ಅದೇ ನೀರುಗಳು ನಿಮ್ಮನ್ನು ಹಿಡಿದಿಟ್ಟಿವೆ ಎಂದು ತಿಳಿಯಿರಿ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. ಅಗ್ನಿನ್ನರೋದೀಧೀತಿಭಿರರಣ್ಯಾರ್ಹಸ್ತಚ್ಯುತಿ ಜನಯಂತ ಪ್ರಶಸ್ತಂ दूरेदृशं गृहपतिमधर्युं तमग्निमस्ते वसवोऽन्वन् स्वप्रतिचक्षमवसे कुतश्चित् दक्षायो योदमासनित्याः प्रेद्धो अग्नेदीदिः पुरो नोजस्रजा सूर्यायविष्ठ त्वां शश्वन्तमुपायन्ति वाजाः प्रदे अग्नयोऽग्निभ्यो वरं निःसुवीरासस्वसुतन्तद्युमन्ताः यत्र नरः समासते सुजाताः दानो अग्ने धियालयं सुवीरं स्वपत्यं सहस्य प्रशस्तम् नयं यावातरति जातु मावारे उपजमेति युवतिः सुदक्षं दोषावस्तोर्हविष्मती घृताची उपस्वेन मरमदिर्वसूयुः विश्वा अग्ने पदहाराजीर्येभिस्तपोभिरदहोजरूथम् प्रविश्वरम् चादयस्वामी वाम्। आयस्ते अग्नयिधते अनीकं वसिष्ठसुक्रतीति वः पावक उतो न येभिस्तपथैरिहस्याः वियेते अग्ने भेजिरे अनीकं मर्तानसः पित्र्यासः पुरुत्रा उतो न येभिः सुमना इहस्याः इमे नरो वृत्रहत्येषु शूरा विश्वा देवीरभिसन्तु मायाः ये मेधियम् वनयन्त प्रशस्ताम् मासूने अग्ने निषदामनृणाम् मासेषसो वीरता परित्वा प्रजापतिषु दुर्यासु दुर्या यमस्वी नित्यमुपयाति यज्ञम् प्रजावन्तम् स्वपत्यम् क्षयम् नः सृजन्मनाशेषसा वा वृधानम् पाहि नो अग्ने रक्षसो अजुष्टात् पाहि धूर्तेररुषो अघायोः त्वायुजावृतनायोऽग्रभिष्याम् सेदग्निरग्नीङ्रत्यस्त्वन्यान्यत्र वाजीतनयो वीळुपाणिः सहस्रपाथा अक्षरा समेति सेदग्निर्योपनिष्ठतो निपाति समेद्धारमङ्गसमुरुष्यात् जातासः परिचरन्ति वीराः अयं सो अग्निराहूतः पुरुत्रायमीशानः समिदिन्धे हविष्मान् पर्यमेत्यध्वरेषु होता त्वे अग्न आहवनानि भूरीशानास आजुहुयामनित्या उभा शृण्वन्तो वहतु वियेधे इमो अग्ने भीततमानि हव्याजस्रो वक्षि देवतादिमच्छ प्रतीनयीं सुरभीनिव्यन्तु मानो अग्ने वीरते परादा दुर्वाससे मातये मानो अस्यै मानाः क्षुधे मा रक्षसा ऋता वो मानोदमे मापनाजूहूर्थाः नो मे ब्रह्माण्यग्नमुच्छदाधित्वम् देवमघवद्भ्यः सुषूदः रातौ स्यामोभयास आदे यूयम् पात स्वस्तिभिः सदा नः त्वमग्ने सुगभो रण्वसंरत्सुधीती सूनो सहसोदितीः मा त्वे जातनये नित्याधर्मा वीरो अस्मन्नर्यो विदासीत् मानो अग्ने दुर्भृतये सचेषु देवेद्धेष्वग्निषु प्रवोचः माते अस्मान् दुर्मतयो भ्रमाच्चिद्देवस्य सूनो सहसो न सन्त समर्थो अग्ने स्वनीकदेवानमर्त्यो आजुहोति हव्यम् स देवता वसुपनिम् दधाधियम् सूरिरक्षी पृच्छमानयेति महो नो अग्ने सुविजस्य विद्वान् प्रयम् सूरिभ्यावह विरन्तम् येन वयम् सहसा वन्मदेवा वीक्षिता सायुषा सुवीराः नो मे ब्रह्माण्यग्नमुच्चसाधित्वम् देवमघवद्भ्यः सुषूदः रामौ स्यामोभयासा ते यूयम् पात स्वस्तिभिः सदा नः। जुषस्वनः अद्य शोचा बृहत्य जतम् धूमगृह्णन् उपस्पृश दिव्यम् दानस्तोभैः संरश्मिभिस्ततनः सूर्यस्य न राजम् दस्य महिमानमेषामुपस्तोषामय जगतस्य यज्ञैः ये सुकृतमस्तु च योधियम् धास्वदन्ति देवा उभयानि हव्या ईलेन्यम् वो असूरम् सुदक्षमन्तर्दूतम् रोदसी सत्यवाचम् मनुष्वदग्निम् मनोनाशमिद्धान्तमध्वराय तदविन्महेम सपर्यवो भरमाना अभिज्ञप्रवृञ्जते नमसा बर्हिरग्नौ आजुह्वानाघृतपृष्ठम् बृषध्वदध्वर्यवो हविषामर्चयध्वम् स्वाध्यो विदुरो देवयन्तोऽसि श्रयूरथयुर्देवता पूर्व। उर्वीषि मातरारिहाने समग्रुवो न समानेष्वञ्जन् उतजोषणे दिव्ये महीन उषासानक्ता सुदुघेव धेनुः बर्हिषदा पुरुहूते मघोनी आयज्ञये सुविराय स्वजेताम् विप्रायज्ञेषु मानुषेषु कारू मन्ये माम् जातवेदसाय दध्यै ऊर्ध्वन्नो अध्वरम् कृतम् हवेषुता देवेषु वनथो भार्याणि आभारती भारतीभिः सजोषानिला देवैर्मनुष्येभिरग्निः सरस्वती सारस्वतेभिर्वाक्तिस्रो देवीर्बर्हिरेदम् सदन्तु तन्नस्तुरीपमथ पोषयिष्णुदेवत्वष्टर्विराणानस्य स्म यतो वीरः कर्मण्यः सुदक्षो युक्तग्रावाजायते देवतामः वनस्पदेव सृजोपदेवानग्निर्हविः सूदयाति चेदुहोता सत्यतरो यजाति यथा देवानाम् जनिमानिवेद आयाह्यग्ने समिधानो अर्वागिन्द्रेण देवैः सरथम् सुरेभिः बर्हिर्नास्तावदीतिः सुपुत्रा स्वाहा देवा अमृता मादयन्ताम्। अग्निम् वो देवमग्निभिः सजोषाजिष्ठम् दूतमध्वरे कृणुध्वम् यो मर्त्येषु निध्रुविर्हृदा पातपुर्मूर्धा घृतान्नः पावकः क्रोधदस्वोदयवासे भिष्यम् यदा मनः संवरणाद्यस्थात् आदस्य वातो अनुवाति शोचिरथस्वते वृजानम् कृष्णमस्ति उद्यस्य तेन वजातस्वग्नेतरम् जरायिहाराः अच्छाद्यामरुषो धूमये दिशम् धूतो अग्नयीयसे हि देवान् यस्य ते पृथिव्याम् वायो अश्रेतृषुयन्नाथमृतजम्भैः सेनेव दृष्टा प्रतिदृष्टये धियमनदस्मजुह्वावेक्षि तमेतोषातमुषशीलविष्टमग्निमत्यम् न मज्जयन्त नराः निशिताना अतिथिमस्य योनौ दीताय शोचिलाहूतस्य वृष्णाः सन्दृक्ते स्वनीकप्रतीकम् व्यद्रुक्मूलरोचसमुपाते दिवो न ते तन्यजुरे दिशुष्मश्चित्रो न शूरः प्रतीचक्षिभानुम् यथा वस्वाहाग्नयेदासे ममलीलाभिर्घृतवद्भिश्च हव्यैः तेभिर्नो अग्ने अमीतैर्महोभिः सतम् भूर्भिराजासीभिर्निपाहि या वा ते सन्ति दासुषे अधृष्टा गिरो वाजाभिर्नृपतीरुष्याः ताभिर्नः सूनो सहसो निपाहि त्वत्सूरीम् च ऋन्द्रेम् जातवेदः निर्यत्पूते भस्वधीतिस्सु दीर्घात्वया कृपाधन्वा आरोचमानः आयो मात्रो ऋषेण्यो जनिष्ठदेवयज्ञाय सुक्रतुः पावकः एतानो अग्ने सौभागादिधीह्यभिक्रतुम् सुचेत संवदेव विश्वास्तोतृभ्यो गृणते स सन्तु यूयम् पात स्वस्तिभिः सदा नः। शुक्राय भानवे भरध्वम् हव्यम् पतिम् चाग्नये सुपूतम् यो दैव्यानि मानुषाजनोष्यन्तर्विश्वानि सकृत्स्वा अग्निस्तरुणश्चिरस्तु यतो निवृष्टो अजनिष्टमातुः संयोगना युवते शुचिदन् भूरि चिदन्नासमिदत्ति सद्यः अस्य देवस्य नमदजनीकेयम् मनतासस्वेतम् च गृभ्रे नियोगिमहम् पौरुषेयी मुवोच दुरोचमग्निराजवे सुशोच। अयम् कविरकविषु प्रचेतामर्तेष्वग्निरमृतो निधायि समानो अत्र जुहुरः सहस्रः सदा त्वे सुमनसस्याम। आयो योनिम् देवदेतम् सदा रक्षत्वाह्या अग्निरमृता प्रदारीत्। तमोषधीश्च बलिनश्च गर्भम् भूमिश्च विश्वधाय संविभर्ति। ईशेह्या अग्निरमृतस्य भूरेरीशे रायः सुवीर्यस्य धातोः। मा त्वा भजन्दागतामन्नवीरामाप्सवः परिषदाममाधूवः। परिषद्यम् चरणस्य रेग्नो नित्यस्य राजः पदायस्याम। न शेषो अग्ने अन्यजातमस्य चेतानस्य वापसो विदुक्षः। न हीद्रभायारणसुते भोऽन्योधर्यो मनसामन्तबाहु। अथाचितो कः पुनरुत्सजेत्यानो वाज्यभीषाणे द्रव्याः। त्वमग्ने मनुष्यतोरिपाहि त्वमूनसहरामन्नवद्यात्। सन्त्वाध्वस्मन्वदभ्येदुपाधः संरयस्पृहयायः सहस्री। एतानो अग्ने सौभागादिदेह्य विक्रमम् सुचेतसंवदेम। विश्वास्तोतृभ्यो गृह्णते स सन्तु यूयम् पात स्वस्तिभिः सदा नः। प्राग्नये वसे भरध्वङ्गिरम् दिवो रतये पृथिव्याः। एवं विश्वे राममृतानामुपस्थे वैश्वानरो वा वृधे जागृवद्भिः। दृष्टो दिविधा यज्ञः पृथिव्याम् नेता सिन्धूनाम् वृषभस्त्यानाम्। समानूषीरभिविशो विभाति वैश्वानरो वा वृधानो वरेण। त्वद्भिया विश आयन्नसिग्नीरसमनाजहातीर्भोजनानि। वैश्वानरपुरवेशोऽसुजानः पुरोजग्ने तरजन्नदीदे। तव त्रिधातु पृथिवी बुदद्यौर्वैश्वानरव्रतमग्ने सचन्त। त्वम् भासा रोदसी आततन्ताजस्रेण शोचिषा सोऽसूजानः। त्वामग्ने हरिरो वामसानागिरस्रन्ते धुनायो घृताचीः। पतिम् कृष्टीनाम् रथ्यम् रयीणाम् वैश्वानरमुषसाम् केतुमह्नाम्। त्वे असुर्याम् हिते वित्तमो दृषन्त। त्वम् दस्योऽङ्ग्रोकासो अग्न आय पुरुज्योतिर्जनजन्नार्याय। स जायमानः परमे व्योमन्नायुर्नपातः परीपासि सद्यः। त्वम् भुवना जनयन्नभिक्रन्नपत्याय जातवेदोदशस्यन्। तामग्ने अस्मे इडमेदाय स्वैश्वानरद्युमतीम् जातवेदः। याराधः पिण्डसि विश्ववारपृथुस्रवो दादुषे मर्त्याय। तन्नो अग्ने मघवद्भ्यः पुरुक्षम् रयिन्निवाजाम् श्रुत्यम् युवस्व। ऐश्वानरमहीनः शर्म यच्छ रुद्रेभिरग्ने वसुभिः सजोषाः। प्रसन्नायो असुरस्य प्रशस्तिम् पुंसः कृष्टीनामनुमाद्यस्य। इन्द्रस्येव प्रतपसस्कृतानि वन्दे दारुम् वन्दमानो विवग्नि। कविम् केतुम् धासिम् भानुमद्रेर्हिन्वन्ति सम्राज्यम् रोदस्योः। पुरन्दरस्य गीर्भिराविवासेऽग्नेर्हृदानि पूर्व्या महानि। न्यक्रतोन्कृतिनो वृद्धवाजः पणीन्द्रश्रद्धा अयज्ञान्। प्रदानस्योऽग्निर्विवाय पूर्वश्च कारापराम् अयजून्। यो अपाचीने तमसि मदन्तीः प्राचीश्चकारतमः तमीशानम् वस्वो अग्निन्द्रिणीषेणागतम् दमयन्तम् पृतन्योन् यो देह्यो वो अनामयद्वधस्नैर्यो अर्यपत्नीरुषसश्चकार स निरुध्यानगोषो यह्वो अग्निर्विशश्चक्रे बलिहृदसहोभिः यस्य शर्मन्नुपविश्वे जनासयेवैतस्तु मतिम् भिक्षमाणाः वैश्वानरो बलमारोदस्योराग्निः सदातपित्रोरुपस्थम् आदेवो ददे बुद्ध्या आवसूनि वैश्वानरमुदीता सूर्यस्य आदामुद्रालवलादापरस्पादाग्निर्ददे दिव आपृथिव्याः। प्रभो देवम् चित्सहसानमग्निमस्वन्नभाजिनम् निषे नमोभिः भवानो दूतो अध्वरस्य विद्वान् देवेषु विविधे विदद्रुः आयायज्ञे वत्सा अनुस्वामन्द्रो देवानाम् सख्यम् जुषाणः आदानसुषैर्नदयन् पृथिव्याजम्भेभिर्विश्वमुसधक्मनानि प्राचीनो यज्ञस्तुतितम् प्रीणीते अग्निलीलितो न होता आमातरा विश्ववारेहुपानो यजो यविष्ठजज्ञिषे सुसेवाः सद्यो अध्वरेण चिरम् जनन्तमानुषासो विचेदसो जयेषाम् विशामाधायि विश्वचर्दुरोणे निर्मन्द्रो मधुपचारुता वा असादिप्रदो वह्निराजगण्डानग्निर्ब्रह्मा नृषदने विधर्ता यौश्चयम् पृथिवी वा वृधाते आयम् गोता यजति विश्ववारम् एते द्युम्नेभिर्विश्वमातीरन्तमन्त्रम् ये वारम् नर्यादक्षन् प्रये विशस्तिरन्तश्रोणमाना आये मे अस्य दीधयन्धृतस्य नो त्वामग्नयीमहे वसिष्ठायीशानम् सूनो सहसो वसूनाम् इषम् स्तोतृभ्यो भगवद्भ्यायूयम् पादस्वस्तिभिः सदा नः। इन्द्रेराजातमर्यो नमोभिर्यस्य प्रतीकमाहूतम् घृतेन नरो हव्येभिरीरते सवासाग्निरग्रमुषसामशोचि अयमुष्यसुमहाम् अवेदिहोता मन्द्रो मनुषो यह्वो अग्निः विभागस्य सृजानः पृथिव्याम् कृष्णपविरोषधीभिर्ववक्षे अजानो अग्ने विवासस्तु वृत्तिम् कामस्वधाम्रेणवः कदा भावे मपदायस्सु तत्र राजो मन्दारो दुष्टरस्य साधोः प्रायमग्निर्भारतस्य शृण्वे वियत्सूर्यो न रोचते बृहद्भाः अभियपूरम् मृदानासुतस्थौ द्यूतानो देव्यो अतिथिः असन्नित्ये आहवनानि भूरि भुवो विश्वेभिः सुमनानीकैः सुतश्चेदग्ने गृह्णिणे गृणानः स्वयं वरधरस्तदन्वम् सुजात इदम् वचस्तदसासं सहस्रमुदग्नये जनिषीष्टद्युबर्हाः संयस्तोतृभ्य आपये भवादिद्युमदमीवचारणम् रक्षोः नो त्वामग्नयीमहे वसिष्ठायीशानम् सूनो सहसो वसूनाम् इषम् स्तोतृभ्यो मघवद्भ्यारड्यूयम् पादस्वस्तिभिः सदा नः। अबोधिजानकुशतामुपस्थाद्धोता मन्द्रः कवितामः पावकः। दधाति केतुमुभयस्य जन्तोर्हव्या देवेषु द्रवीणम् सुहृत्सु स सुक्रतुर्यो विदुरः पणीनाम् पुराणो अर्कम् पूर्वभोजसन्नः होता मन्त्रो विशाम् दमूनास्थिरस्तमो ददृशे राम्याणाम् अमोरः कविरदितिर्विवस्वान् सुसंसम् मित्रो अदितिः शिवो नाः चित्रभानुहृदाम् भात्यग्रे पाङ्गर्भः प्रस्वाविवेश ईरेण्यो भोमनुषो जुगेषु समनगासु तज्जातवेदाः सुसंहृता भानुनायो विभाति प्रजिगावः समिधानम् बूधन्त अग्ने यानि दूत्या देवान् ब्रह्मकृता गणेन सरस्वती मधुरो अश्विनापो यक्षी देवान् रत्नहेयाय विश्वान् त्वामग्ने समिधानो वसिष्ठो जरोधं हन्यक्षीराये पुरन्धिम् पुरुणीशायातवेदो जलस्य यूयम् पात स्वस्तिभिः सदा नः। उषो न जानः पृथुपाजो अश्रेद्दविद्युदत्तीर्यच्छोऽसु जानः वृषावनिःशुचिराभाति भासाधियो हिन्वानभूसतीरजीवः स्वा अन्नवस्तो ऋषदामरोचि यज्ञन्तम् बाणामुसुयो न मन्व अग्निर्जन्मानि देव आविविद्वान् द्रवद्धूतो देवया वामनिष्ठः अच्छागिरो मदयो देवयन्तीरग्नियन्ति द्रवीणम् भिक्षमाणाः सुसन्दृशम् सुप्रतीकाम् स्वञ्चम् हव्यवाहमरतिम् मानुषाणाम् इन्द्रम् नो अग्ने वसुभिः सजोषा रुद्रम् रुद्रेभिरावः बृहन्तम् आदित्येभिरदीतिम् विश्वरण्याम् बृहस्पतिर्विश्ववारम् मन्द्रम् होतारमुषियोनिविष्टमग्निम् विषयीयते अध्वरेषु सैक्षपाभाभद्रहीनामतन्द्रो दूतो यथाय देवान्। अस्य ध्वरस्य प्रकेतो न हृदे त्वदमृता मादयन्ते आविश्वेभिः सरसं याहि देवैर्न्यग्ने होता प्रथमः स देह त्वामीरते अजिरं दूत्याय हविष्मन्तः सदमिन्मानुषासः यस्य देवैरासदो बर्हिरग्नेः अन्यस्मै सुदिनाः भवन्ति। त्रिश्चिदक्तोः प्रतीकिदुर्वसो नेत्वे अन्तर्दासुषे मर्त्याय मनुष्वदग्नयक्षि देवान् भवानो दूतो अभिषस्तिपावा अग्निरीसे बृहतः ध्वरस्याग्निर्विश्वस्य हविषः कृतस्य कृतं ह्यस्य वसवो जुषन्ताथा देवादधिरेह व्यवाहम् आग्ने विरज्याय देवानिन्द्रज्येष्ठास इह मादयन्ताम् इमं यज्ञं दिवि देवेषु धेहि यूयं पात स्वस्तिभिः सदा नः। अगन्नमानमादायविष्ठाञ्जोदीताय समिद्धस्वे दूरोणे चित्रभानुं रोदसी अन्तरुर्वी स्वाहुतं विश्वतः प्रत्यञ्चम् समह्ना विश्वादुरितानि साह्वानग्निष्टभेदमहाजातवेदाः स नो रक्षिषद्दुरितादमद्यादस्मान् क्रीडत उत नो मघोनाः त्वं वरुण उत मित्रो अग्ने त्वां वर्धन्ति मतिभिर्वसिष्ठाः त्वे वसु सुषणनानि सन्तु यूयं पाद स्वस्तिभिः सदा नः। नाग्नये विश्वसुचेऽधिगन्धे सुरग्ने मन्माधीतिम् भारध्वम् भरे प्रीणानो वैश्वानराजयता ये मतीनाम् त्वमग्ने रोचिषासोऽशूचान आरोदसी अवृणाजायमानः त्वम् देवाम् अभिसस्तेरमुञ्चो वैश्वानरजातवेदो महित्वा जातो यदग्ने भुवनाव्यख्यः पशून्न गोपायर्यः परिज्मा वैश्वानरब्रह्मणे विन्दगातुम् यूयम् पादस्वस्तिभिः सदा नः। समिधा जातवेदसे देवाय देवहूतिभिः हविर्भिः शुक्रसोजिषे नमस्विनो वयम् दासेमाग्नये वयम् ते अग्ने समिधा विधेम वयम् दासेम सुष्ठुतीयजत्र वयम् घृतेनाध्वरस्रहोदर्वयम् देव हविषा भद्रसोचे आनो देवेभिर्वदेवहूतिमग्ने याहि वषट्कृतिम् जुषाणः तुभ्यम् देवाय दासदस्यामयूयम् पादस्वस्तिभिः सदा नः। उपसत्याय वीरुष आस्ये जुहुदा हरिः यो नो नेदिष्टमाप्यम् यः पञ्चचर्षणीरवीरेदमे कविर्गृहपतिर्युवा स नो वेदो अमात्यमग्ने रक्षतु विश्वदाः उदास्मान् पात्वम् गासः कमन्नस्तोमग्नये दिवस्येनाय जीजनम् वस्वः कुविद्वनादीनः स्वार्गायस्य श्रियो धृते रजिर्वीरवतो यथा अग्ने यज्ञस्य शोचतः सेवाम् वेदुवरकृतिमग्निर्जोषत नो गिराः यजिष्ठो हव्यवाहनः नित्वानक्ष विस्पदे द्युमन्तम् देव धीमहि सुवीरमग्न आहुत क्षतामुस्रश्च दीनिः वयम् सुवीरस्त्वमस्मयोः उपत्वा साधयेन नो विप्रासोऽयन्ति धीतिभिः उपाक्षरासहस्रिणी अग्निरक्षांसि सेधति शुक्रसो चिरमत्यः शुचिः पापकलीड्याः स नो राधांस्याभरेशानः सहसो यः भगश्च दातुवार्यम् त्वमग्ने वीरमध्यसो देवश्च सविता भगाः दिदिश्च दाधिवार्यम् अग्ने रक्षा नो अम्घसः प्रतिष्मते परीषतः तपिष्ठैरजरोदः अथा मनीनायस्य नाहृष्टो नृपीतये ऊर्ध्ववासदभूजिः तन्नः पाह्यम् रसो दोषावस्तरघायतः दिवानक्तमदाभ्य येनावो अग्निर्नमसोर्जो नपातमाहूवे प्रियम् चेदिष्ठमरतिम् स्वध्वरम् विश्वस्य दूतमृतम् स योजते अरुषा विश्वभोजसा सदुद्रभस्वाहुतः स्वब्रह्मा यज्ञः सुसमीवसूनाम् देवम् राधो जनानाम् उदस्य सोऽजिरस्यादायुह्वानस्य वीरुषाः उद्धूमासो अरुषासो दिविस्पृतस्तमग्निमिन्धते नराः अन्त्वा दूतम् गृह्महे यतस्तमम् देवावीतयेवः विश्वासूनो सहसो मत्तभोजनानास्पदत्यत्वेमहे त्वमग्ने गृहपतिस्त्वम् होता नो अध्वरे त्वम् होता विश्ववारप्रचेतायक्षिरेषि च वार्यम् कृधिरत्नम् यजमानाय सुक्रतो त्वम् हिरत्नधा असि आराजितेषि विश्वपृथ्व्यम् सुतम् सोऽयश्च दक्षते। त्वे अग्ने स्वाहुतप्रियासः सन्तु सूदयाः। यन्तारो ये मघवानो जनानामूर्वान्दयन्तगोणाम् एषामिलाहृदहस्तादुरोणाम् तांस्रायस्वनहस्रध्रुवो निजो यच्छा नः शर्म दीर्घश्रुत् समन्त्रया च जिह्वया वह्निरासा विदुष्टरः। अग्नेरयम् मघवद्भ्यो न आवाहव्यदातिम् च सूदय। ये राधांसि मघाकामेन श्रवसो महः। अम्भसः पिबृहि पत्रिभिष्टम् सदम्भोर्भिर्यविष्ट्य देवो वो द्रविणोदाः पूर्णाम् विवष्ट्यासिजम् उद्वासिञ्चध्वमुपवावृणध्वमादिद्वो देववोहते। तम् होतारमध्वरस्य प्रचेतसम्बन्धिम् देवा आगृण्वत। तथातिरत्रम् विधते सुवीर्यमद्यर्जनाय दाशुषे। अग्ने भव सुषमिधासमिद्धमुत बर्हिरुर्भिरा विस्तृणीताम् उत द्वारामुषतीर्विश्रायन्तामुत देवामुषदावहेह। अग्ने वीहि हविषा यक्षि देवान् स्वध्वराकृणुयातवेदः स्वध्वराकारति जातवेदा यक्षद्देवान् अमृतान् विप्रयच्छ। वंशविश्वावार्याणि प्रेतः सत्या भवन्ताशिषो नो अद्य। त्वामुचेदधिरेह व्यवाहम् देवासो अग्न ऊर्जापादम् दादस्याममहो नो रत्नाविदधय्यानः। ते हयत्पितरश्चिन्द्रेन्द्रविश्वा वामाचरितारो असन्वन्। ते गावः सुदुघास्त्वे ह्यश्वास्त्वं वसुदेव यते वनिष्ठः। राजे वैगणीभीक्षे सेवामद्युभिरभिदुष्कविसन्। विशालिनो मघवङ्गोभिरस्वैस्वायनश्रीराजे अस्मान्। इमामुत्वापस्पृधानासो अत्र मन्द्रायो देवयन्तीरुपस्थो। अर्वाची देवत्या राजये तस्यामदे सुमताविन्द्रशर्मन्। धेनुन्नत्वा सूयवासे सुदुक्षन्नुपब्रह्माणि ददृगेव दृष्टः। स्वामिन्ने गोपतिं विश्व आहारेन्द्रस्तु मतिं गन्त्वच्छ। अन्नां त्रिचित्तप्रधाना सुदास इन्द्रो गाधान्यकृणोत्सुपारा। शर्धन्तम् दिव्यमुदसस्य नव्यश्रापम् सिन्धूनामकृणोदसस्तीः। पुरोणायिर्दुर्वसो चक्षुरासीद्राजे मत्स्यासो निशीता अपीव। सृष्टिम् चक्रभृगवो दृष्टसखासखायमतरद्विषोजोः। आर्थासो भलानसो भलन्तालीनासो विषाणिनः शिवादाः। आयोदयत्सधमा आज्ञस्य कव्यादृत्सुभ्यो अजगण्युधारेण। स्वराध्यो अदितिम् श्रेवयम् गर्भे परुष्णीम्। मह्नादिव्यत्पृथिवीम् पत्यमानः परुष्कविराजयच्चायमानः। ईयुरर्थन्यर्थम् परुष्णीमासुश्चरेदाभिवित्वम् जगाम। सुदासीन्दः सुदुगामित्रानरन्धयन्मानुषे वध्रीवातः। ईयुर्गावोलयवा साधकोपायसा कृतमभिमित्रम् चिदासाः। कृष्णीनावः कृष्णीनि प्रेरियासृष्टिम् चक्रमीवरन्दायश्च। एकम् तयोविम् सतिम् दस्रवस्यामयी कर्णयोर्जहान् राजान्यस्ताः। तस्मो न सर्वन्निसीदादिबर्हिः शूरः सर्गमकृणोदिन्द्रायेषाम्। अधकृतमङ्गपटनम् वृद्धमत्सुरद्रक्यङ्गरेणग्वज्रबाहुः अत्र सख्याय सख्यम् बाल्यम् भोजे अमरन्नलुत्वा सद्यो विश्वादृङ्गितान्येषामिन्द्रः पुरस्सहसा सप्तदत्तः यानवस्य भाग्येष्णपूर्वम् विदधे वृद्धवाचम् षष्टिर्वीरासो अधिषड्डु भोजु विश्वेन्द्रस्य वीर्या कृतानि इन्द्रेणैते तृत्सभो मे वीषाणा आपो न दृष्टाः धवन्तनीतीः दुर्मित्रासः प्रकलनिर्माणायुर्विश्वानि भोजना सुदासे अर्धम् वीरस्य श्रुतपामनिन्द्रम् परासर्धम् तम् नुनुते अभिक्षाम्। इन्द्रो मन्युम् मन्युम्यो विमाय भेदे पथो वर्तनिम् पत्यमानः आद्रेण सिद्धद्वेकम् चकारसिंह्यम् चित्रे त्वेनाजघान अवस्रक्तीर्वेश्यावृष्टरिन्द्रः प्रायच्छद्विश्वा भोजना सुदासे शश्वन्तो हि तत्र भेदस्य जिच्छर्धतो विन्दरन्धिम् मर्त्राङ्गेन स्तुवतो यः कृणोति दिग्मम् तस्मिन् निजहि वज्रमिन्द्र आवदिन्द्रम् यमुना तृत्सवश्च प्रात्र भेदम् सर्वदा तामुषायते अजासश्च सिद्रभो यक्षवश्च बलिम् शीर्षाणि जभ्रुनश्यानि न इन्द्रसुमतयो न राजः सञ्चक्षे पूर्वाः वृषसो न नूत्नाः देवाकञ्चिन्मान्यमानम् जघन्तात्मना बृहतः संरम्भे प्रये गृहातमामधुस्वाजापरासतः दुर्वसिष्ठः ते भोजस्य रक्षम् मृगन्ताधा सूर्येभ्यः सुदिनाभ्योच्छान् द्वेरप्तुर्देववातस्य देवोद्वारथा वधूमन्ता सुदासाः अर्हन्नग्ने वैजवनस्य दानम् होते वसद्मवर्ये विरेभन् चत्वारो मा वैजवनस्य दानास्मद्दिष्टयः कृशनिनो निरेके विग्रासो मा पृथिविष्टाः सुदासस्तोकम् तोकाय श्रवसे वहन्ति यस्य श्रवो रोदसी अन्तरुर्वी शीर्ष्णे शीर्ष्णे विभवाजाः विभक्ता सप्तेदिन्द्रन्न स्रवतो गृह्णन्ति नियुध्यामधिमासितादभीके इमम् न रोमरुतस्य दासन्न पितरम् सुदासाः अविष्टनामय्यवनस्य केतम् दूनासम् क्षत्रमलम् दुभोयु। सिग्मशृङ्गाषभो न भीम एकः पृष्टीश्चावजाधिप्रविश्वाः यस्य स्वतो अदासुतो गजस्य प्रयन्तासि सुष्वीतराजवेदाः त्वम् भत्यदिन्द्रपुत्समावशुश्रूषमानस्तन्वावर्ये दासंयच्छुष्टम् कुजभञ्जस्मारम् धय आर्जुनेयाय शिक्षन् त्वम् धृष्णो दृषदा वीतहं प्रापो विश्वाभिरूतिभिः सुदासम् प्रपौरगुत्सिम् त्रसदस्युमाभाक्षेत्रसादा वृत्रहत्येषु पूर्वम् त्वम् नृभिर्भ्रमणो देववीतौ भूरीनि वृत्राहर्यस्वहंसि त्वन्निदस्यम् सुमूरिन्धुनिञ्चास्वापयोदभीतये सुमन्तु तव च्योत्नानि वज्रहस्ततानि न भयत्पुरो नमतिम् च सद्यः निवेशने सततमाविवेशीरहम् च वृत्रम् नमोचि बुदाहन्। सरातात इन्द्रभोजनानि रातहं जागदाशुरे द्वारे कृष्णे देहरीवृषायवद्यन्तु ब्रह्माणि पुरुषाकवादम् माते अस्यां सागता वन्वरिष्ठा वघाज भूमहरिवः परालै राजस्वनोमृगेभिर्वरूथैस्तव प्रियासः सूरिषु स्याम प्रियासयित्ते मघवन्नभिष्टौ नरो मदेव शरणे सदायः दुर्वधम्यात्वम् श्रीह्यति जिह्वायसंस्यम् करिष्यन् सद्यश्चिन्नुते मघवन्नभिष्टौ नरः संसन्त्युक्षसा उक्था हमेभिर्विफणीन्द्रासन्नस्मान् व्रीणेष्वयुज्याय तस्मै एते स्तोमान् नृतमदुभ्यमस्मद्यम् चोददतो मघानि एषामिन्द्रहत्ये शिवो भूः सखा च शूरो विदा च नृणाम् नो इन्द्रशूरस्तवमानभूती ब्रह्मजूतस्तन्वा वावृधस्व उपनो वाजान्विमेह्युपस्तीन् यूयम् पादस्वस्तिभिः सदा। उग्रोदज्ञे वीर्याय स्वधापाञ्चक्रिरपोरयोयत्करिष्यन् यद्भिर्युवा नृषदा नमोभिस्त्रादान इन्द्रेण सोमहश्चित् हन्ता वृत्रमिन्द्रः प्राविहेन्नु भीरो जरिदारभूति कर्ता सुदासे अहवामुरोगम् दाता वसुमुहुरादासुषे भूत् युध्मो अनर्वाघजगत्समद्वासूरः सत्राषाद्जनुषेमराः यास इन्द्रः स्वोजा विश्वम् शत्रूयन्तम् जघान उभेदीन्द्ररोदसीमहित्वावप्रासदवीषीभिस्तु विष्मः निवज्रमिन्द्रो हरिवान् समन्धसामदेषु बाबूवोच वृषाजजानवृषणम् नरायतमोचिन्नारीनर्यम् ससूव प्रयस्येनानीरधनभ्योऽस्तीनः सत्त्वारवेण नः सदृष्णः नो चित्सभ्रेषदेजनो नरेणन्मनो अस्य घोरमाविवासात् यज्ञैर्यैन्द्रे दुवां शिक्षयत्स राजऋतमारुतेजाः यदिन्द्रपूर्वो अपराजशिक्षन्न लज्जायान् कनीयसो देष्णम् अमृतयित्पर्यासीतदूरमाचित्रचित्यम् भरारयिन्नाः यस्ता इन्द्रप्रियोजनो ददासन्निरेके अग्निवत्सखादे वयम् ते अस्याम् सुमतौ चनिष्ठास्यामवरूथे अघ्नतौ निर्वीतौ एष स्तोमो अजिक्रहतृषादमुदस्तामुर्मघवन्नक्रपिष्ट राजस्कामो जरिदानन्द आगन्त्वमङ्गसक्रमस्व आशकोलः सदा इन्द्रत्वयताजायुषेधात्मना जये मघवानो विदन्ति पश्येषिते चरित्रे अस्तु शक्तिर्यूयम् पादस्वस्तिभिः सदा। असाविदेवम् गोदीजीगमन्धोऽन्यस्मिन्निन्द्रो बुबोध बोधामदरित्वा हर्यस्वयज्ञैर्बोधानस्त्वमन्धसोमदेषु प्रयन्ति यज्ञम् विपयन्ति बर्हिः सोममादो विदशे दुग्धवासः न्यप्रयन्ते यशसो गृभादादूरगोबद्धो वृषणो वृषाः त्वमिन्द्रस्रवीतमा अपस्कः परिष्ठिता अहीनासूरपूर्वीः त्वद्वामग्रे रस्यो ओरसेनादेशन्ते विश्वा कृत्रिमानिशीषा भीमो वीरेषायुधेभिरेषा। विशामपांसि विश्वानर्याणि विद्वान्। इन्द्रः पुरोजनिर्क्रीडानो विदूधोऽतिवज्रहस्तो महिना जघान। न जातव इन्द्रजूजुवर्णो न वन्दनादविष्ठलेद्याभिः ससर्धदर्यो विषूणस्य जन्तोर्मासि अपि गुरुदान्नाः। अभिकृतेन्द्रभूरसद्मन्नते दिव्यङ्गहिमानम् रजांसि। स्वेनाहि रत्नम् रजा जगन्धरत्रन्दम् विविधद्युधातेः। देवाश्चित्ते असुर्याय पूर्वे नक्षत्राय ममिरे सहांसि। इन्द्रो मघानि दयते विषह्येन्द्रम् वाजस्य जोहुवन्दसातौ। कीरिश्चिद्धित्तामवदे जुहावेशानेन्द्रसौभागस्य भूरेः। अमो बभूषतमूते अस्मे आभिक्षत्तुस्त्वावतोपरूता। सखायस्त इन्द्रविश्वहस्यामनमो वृधासो महिलातरुद्र। बन्वन्तु स्मादेव सा समीके एधीति वर्यो मनुषाम् समांसि। स न इन्द्रत्वयतायायुषेधात्मना मघवानो जुनन्ति। पश्येषु ते अस्तु शक्तिर्यूयम् पात स्वस्तिभिः सदा। विपासोमामिन्द्रमन्दतु सुरावहर्यस्वाद्रिः। सोदुर्बाहुभ्याम् सुयतो नार्वा। यस्ते मदो युज्यश्चारुरस्ति येन नृत्तानि हर्यस्वहंसि। स त्वामिन्द्रप्रभूवसो ममत्तु। बोधासु मे मघवन्नाशमेनाम् याम् ते वसिष्ठो अर्चति प्रशस्तिम्। इमा ब्रह्म समादे जुषस्व। श्रुचीहमम् विविपानस्याद्रेर्बोधा विप्रस्याच्च सोमनीषाम्। ग्रीष्मादुभांस्यन्दमासदेमा न ते गिरो अपि वृष्ये दुरस्य न सुष्ठुतिमा सूर्यस्य विद्वान्। सदा ते नामस्वयसोऽग्नि। भूरिः ते सपनामानुषेषु भूरिमनीषीरपते त्वामित्। मारे अस्मन्मघवञ्ज्योक्काः तुभ्येदिमासनासूरविश्वातुभ्यम् ब्रह्माणि वर्धना कृणोमि। तन्द्रभिर्हव्यो विश्वधासि। नो चिन्नुते मन्यमानस्य तस्मोदश्रुवन्ति महिमानमुग्र। न वीर्यमिन्द्रतेन राधाः। ये च पूर्वर्षयो ये च नूत्ना इन्द्रब्रह्माणि जनयन्त विप्राः। अस्मे ते सन्तु सख्या शिवानि यूयम् पाद स्वस्तिभिः सदा नः। उत ब्रह्माण्यैरस्रवस्येन्द्रम् समर्ये मारयावशिष्ट। आयो विश्वानि समदानोपश्रोतामयीव सोमचांसि। अजामि घोषिन्द्रदेवजामिवाचि। मयि समाजश्चिकेतनीतम् भांसिवर्षमान्। युजेरथम् गवेषणम् हरिभ्यामुपब्रह्माणि जुषाणमस्तु। विभागणिकश्चरोदजीवयित्वेन्द्रो वृत्राण्यप्रतीजन्वान्। आपश्चित्तिभ्यस्तर्यो बोलक्षणम् नृतम् जरितारस्त इन्द्र। याहि वायुर्न नियुतो नो अच्छा त्वम् निधिभिर्दयसे विवादान्। ते त्वामदा इन्द्रमादयन्तु सुष्मिणम् सुविलासं चरित्रे। एको देवत्रादयदेहिमत्तास्मिञ्छूरसवाने मादयस्व। एवेन्द्रं मृषणं वज्रबाहुमसृष्टासो अभ्यर्चन्तर्कैः। स नस्तुतो वीरवधातुको मद्यूयम् पाद स्वस्तिभिः सदा नः। योनिष्ट इन्द्रसदने अकारितमानृभिः पुरुहूतप्रयाहि असो यथा नो विदावृधे ततो वसूनि ममदश्च सोमैः गृभीतम् ते मन इन्द्रद्युवर्णाः सुतः सोमः परिषिक्ता मधूनि विसृष्टतेनाभरते सुरक्तिरियमिन्द्रम् जोहुपति मनीषा आनो दिव आपृथिव्यारीनिदम् बर्हिः सोमपेयायाहि महन्तत्वाहनयो मध्यञ्चाङ्गूषमच्छा तव संवराय आनो विश्वाभिरुचिभिः सजोषा ब्रह्मजुषाणो हर्यस्वयाहि परीवृजत्सवीरेभिः सुषिप्रास्मे दधद्वृषणम् सुष्मामिन्द्र येन स्तोमो महउराय माहे धुरीवाच्यो न वाजयन्नधायि इन्द्रत्वायमर्कयीष्टे वसूनाम् दिवीरद्यामधीमश्रोमासन्धाः देवानाइन्द्रवार्यस्य मूर्धिप्रदे महीं सुमतिम् वे विदाम युषम् बिन्वमघवद्भ्यः सुवीराम् यूयम् पाद स्वस्तिभिः सदा नः। आदे महेन्द्रोऽत्युग्रसमन्यभो यत्समरन्तसेनाः पतादित्यन्नर्यस्य बाह्वोर्मा देवनो विश्वध्या अग्निचारीः निदुर्ग इन्द्रस्वशिष्यमित्रानभियेनो मत्तासो अमन्ति आरेतम् संसं गृणिर्निप्सोरानो भरसंभरणम् वसूनाम् शतं ते श्रीप्रन्नोदयः सुदासे सहस्रम् संसाबुधरातिरस्तु जहिवधर्वरुणो मर्त्यस्यास्मे द्युम्नमधिरत्नम् च देहि त्वावतो हीन्द्रक्रत्वे अस्मि त्वावतो विदुःसूररातौ विश्वेदारिगणीवौघ्राङ्कोकः कृणुष्णहरिभो नमद्धीः उत्सादेते हर्यस्वाय शूरमिन्द्रेदहो देवदूतमियानाः सत्रागृधि सुघनाशूरभृत्रा भयम् तरुत्राश्रया भवाजम् एवान इन्द्रवार्यस्य मूर्धिप्रदे महीं सुमतिम् वे विदाम इदम् बिन्वमघवद्भ्यः सुवीराम् यूयम् पाद स्वस्तिभिः सदा नः। न सोमयेन्द्रमसूतो ममादना ब्रह्माणो मघवानम् सुदासाः तस्मामुक्तम् जनये यज्जुजोषन् प्रपन्नवीयः शृणवद्यथा नः। उक्तमुक्ते सोम इन्द्रम् ममादनीथे नीथे मघवानम् सुदासाः यदि समानदक्षा अवसेहवन्दे चकारता कृणवन्नो नमन्याजानि ब्रुवन्ति वेधसः सुतेषु जनीरिभवतिरेकः समानो निमानये पुरैन्द्रस्तु सर्वाः एवासमाहुरुतशृण्डयेन्द्रयेको विभक्ता तरणिर्मघानाम् यशस्तुराभूतयो यस्य पूर्वीरस्मे भद्राणि सश्चरप्रियाणि एवावरिष्ठ इन्द्रमूतयेन्द्रेन् कृष्टीनाम् वृषभम् सुते गृह्णाति सहस्रिणौपनो माहिमाजान्यूयम् पाद स्वस्तिभिः सदा नः। इन्द्रम् नरो नेमधीताहवन्देयकार्यायुजयेधियस्ताः शूरो नृषादासवसस्य गान आगोमतिव्रजे भजात्वन्नाः य इन्द्रसुष्मो मघवन्ते अस्य शिक्षासखिभ्यः पुरुहूतनृभ्यः त्वम् विरुणामघवन्विचेता अपावृधिपरीवृतन्नराधाः। इन्द्रो राजा जगदश्चर्षणीनामधिक्षमिरूपम् यदस्ति ततो देवसो दद्राध उपस्तुतस्य सर्वाय नूचिन्न इन्द्रो मघवासहूती आनो वाजन्नियमतेन भूति अनूनायस्य दक्षिणापीपाय वामन्वृभ्यो अभिवीतासहिभ्यः नू इन्द्रराजेव दैवस्कृधीन आते मनोपवृत्याममघाय गोमदस्वा भद्रसा भद्यन्तो यूयम् पात स्वस्तिभिः सदा नः। ब्रह्माण इन्द्रोपायाहि विद्वानर्वाञ्चस्ते हरायः सन्तु युक्ताः विश्वे विद्धित्वा विहवन्तमर्ता अस्माकमच्छ्रेणिः विश्वमिन्व हवन्त इन्द्रमहिमाव्यानद्ब्रह्म यत्त्वासि सवसिन्नृषीणाम् आयद्वज्रम् दधिरे हस्त उग्रघोरः सङ्कृत्वा ज्येष्ठा अषाढः तव प्रणीतीन्द्रजोहूबाणान् संयन्नृन् रोदसी निनेथ महे क्षत्राय नवासेहि जज्ञे तूतु चिन्तित्तूतु जिरसि स्मत् येभिर्न इन्द्राहरतरचरुमेत्रासोहिक्षितयः प्रतियच्चष्टे अनृतमनेना अवद्विता वरुणो मायीनः स्यात् वोचे मेदिन्द्रम् अघवानमेनम् महो राजो राधसो यद्दधन्नः यो अर्चतो ब्रह्मगतिमविष्ठो यूयम् पात स्वस्तिभिः सदा नः। अयम् सोम इन्द्रतुभ्यम् स्वन्भानुप्रयाहि हरिवस्तलोकाः पिबात्वा अस्य सुषोदस्य चारोर्दतो मघानि मघवन्निजानः ब्रह्मन्वीर ब्रह्मगतिम् जुषाणोर्वाचीनो हरिभिर्याहि यूयम् अस्मिन्नोषधने मादयसोमब्रह्माणि शृणवजिमानाः काते अश्चरम् हृदि सूक्तैः कदा नूनम् ते मघवन्दासेव विश्वामधीरातने त्वायाधामयेन्द्रशृणवोहवेम उतो घाते पुरुष्या आयिदासन्येषाम् पूर्वेषामशृणोर्ऋषीणाम् अथाहन्त्वामघवञ्जोहवीविन्वन्न इन्द्रासि प्रमाधिक्पितेव भोचे मेदिन्द्रम् भगवानमेनम् महो राजो राधसो यद्ददन्नः यो अर्चतो ब्रह्मकृतिमविष्ठो यूयम् पात स्वस्तिभिः सदा नः। आनो देवसवासायाहि दष्मिन् भवा इन्द्रराजो अस्य महे नम्नाय नृपते सुरज्रमहि क्षत्राय पौंस्याय शूर हवन्तमुत्वाहव्यम् विवासिनोषसूराः सूर्यस्य साधौ त्वम् विश्वेषु सेन्योजनेषु त्वम् वृत्राणि रन्धया सुगन्धु अर्हाजिन्द्रसुगिराभ्युच्छान्ततो यत्केतुमुपमम् समत्सु न्या अग्निस्येदसूरो न होताहुमानो अत्र सुभगाय देवाय भयन्ते तायन्द्रये च देवस्तवन्तशूरददातो मघानि यच्छासूरेभ्य उपमम् वरूढम् स्वाभुवो जरणामश्नवन्त भोचे मेदिन्द्रम् मघवानमेनम् महो राजो राधसो यद्ददन्नः यो अर्चतो ब्रह्मगतिमविष्ठो यूयम् पात स्वस्तिभिः सदा नः। प्रभ इन्द्रायमादनम् हर्यस्वाय गायत सखाय सोमाव्ने स त्वम् सेदुःखम् सुदानवपुदध्यक्षम् यथा नराः चकृमासत्यराधते त्वन्ना इन्द्रवाजयुस्त्वम् गव्युः सारक्रतो त्वम् हिरण्ययुर्वासो अजमिन्द्रत्वाजवोऽभिप्रणोऽनुमोर्हन् विद्धि त्वा अस्य नो वसो मानो निरेजवक्तवेजोरम् धीरार्णे ते अभिक्रतुर्मम त्वम् वर्मासि सप्रसः पुरोयोधश्च वृत्रहन् त्वया प्रतिब्रुवे युजा महा उदासियस्य तेनु स्वधावरीसहाः अम्नाते इन्द्ररोदसी तन्त्वा मरुत्वतीव निपुवद्वानी सजावरी अक्षमाणा सहद्युभिः ऊर्ध्वा तस्मान्निन्दवो भुवनन्तस्ममुपद्यवि सन्तेन मन्द्रकृष्टयाः प्रभो महेमाहिवृधे भरध्वम् हृदेदशे प्रसूमतिम् दिशः पूर्वीः प्रजराजर्षणिप्राः गुरुव्यशसे महिने सुभृत्तिमिन्द्राय ब्रह्म जनयन्त विप्राः तस्य व्रतानि नमीनन्ति धीराः केन्द्राम्बाणीरणुत्तमन्युमेव सत्रा राजानन्दधिरे सहध्यै हर्यस्वाय बर्हया समामीन् मूषत्वा बाघरश्चरारे अस्मन्नीरमन् आरात्ताचित्समानम् नागाहीहवासन्नुपश्रुति इमे हि ब्रह्मरसुवेदामसते इन्द्रे रामम् जरिगारो वसूयघोरसेन पादमादधुः राजस्कामो वज्रहस्तम् सुदक्षिणम् पुत्रोणविलमम् भुवे इम इन्द्राय संविदे सोमासो दध्यासिरः ताम् आमदाय वज्रहस्तपीतये हरिभ्याम् याह्योगः श्रवच्छुकर्णयीयदेवसूनाम् नूचिन्नो मद्धिषद्गिराः सत्यश्चित्यः सहस्राणि सदादरन्नगर्दित्सन्तमामीनत् स वीरो अप्रतिष्ठुत इन्द्रेण शूशुभे नृभिः यस्ते धीरासवनानि रत्रहन् सुनोत्या च धावति भवावरूढमघवन्मघोनाम् यत्समजासि श्रद्धतः वित्पादस्य वेदनम् भजे नशाधूनासो भरागयम् सुनोता सोमपाप्ने सोममिन्द्राय वज्रिणे पचता पत्तीरवसे गणध्वनि तृणन्यत्प्रीणते मयाः मा स्नेधरसोमिनो रक्षतामहेऽनुधाम् राज आदुजे तरणिरिज्जयदिक्षेति पुष्यधिरदेवासः कपत्रवेः न किः सुदासो रथम् वर्यासनरीरमत् इन्द्रो यस्य पिता यस्य मरुतोगमत्सगोमतिव्रजे गमद्वाजम् वाजयन्नेन्द्रमर्त्यो यस्य त्वमाविता भुवाः अस्माकम् बोध्यवितारसानामस्माकम् शूरनृणाम् उदिन्वस्य ऋच्छतेम् शोधनन्न जिज्ञुषाः यदिन्द्रो हरिवान्नदभन्ति तां दक्षणम् दधाति सोमिनि मन्त्रमखर्वम् सुधीतम् सुपेशसम् दधात यज्ञेष्वा पूर्वीश्चन प्रसीदयस्तरन्ति तञ्ज इन्द्रे कर्मणा भुवत् कस्तमिन्द्रत्वा वसुमानत्यो दधर्षति श्रद्धायित्ते मघवन्वार्ये जीवाजीवाजम् सिषासति मघोनस्मरत्रहत्येषु चोदयये ददति प्रियावसु तव प्रणीति हर्यस्वसूरिभिर्विश्वातरे मधुरिका तवेदिन्द्रावमं पुष्यसि मध्यमम् सत्रा विश्वस्य परमस्य राजसि न कृष्ट्वा गोषु वृण्वते। त्वम् विश्वस्य धनदादिश्रुतो भवञ्जातजाः। तवायम् विश्वः पुरुहूतपार्थिवो वस्युर्नाम भिक्षते। यदिन्द्रयावतस्त्वमेतावदहमीशीय स्तोतारमिद्दीधिकेयरदापसोरवापत्वाय रासीय। शिक्षेयमिन्नाहयते दिवे राज आकुहचिद्विदे। न हि त्वदन्यम् मघवन्नाप्यम्बस्यो अस्ति पिता च। कर्णित्सीरासदिवाचम् पुरन्ध्यायुजा। आव इन्द्रम् पुरुहूतम् न मे गिरा नेमिम् दष्टेव सध्रुवम्। न दुष्टुतीमर्त्यो वेन्द्रदेवस्वेधन्तम् रयम् न सत्। सुशक्तिमिन्नघवन्तोभ्यम् देष्णम् यत्पार्ये दिवि। अभित्वा सूरनो नुमो दुग्धा इव धेनवाः। ईशानमस्य जगतस्वर्दृशमीशानमिन्द्रतस्थुषाः। न त्वावान्यो दिव्यो न पार्थिवो न जातो न जरिष्यते। अश्वायन्तो भगवन्निन्द्रवाजिनो गव्यन्तस्त्वाहवामहे। अभीषदस्तदा भरेन्द्रज्ञानः पुरोवसुर्हिमघवन् सनमसिपुरे भरेतहव्याः। परानुदस्वमघवन्नमित्रान् सुरेवानो वसूकृधि। अस्माकम् बोध्यपितामहाधने भवा वृधः सखीनाम्। इन्द्रक्रतुम् नाभारपिता पुत्रेभ्यो यथा। शिक्षा नो अस्मिन् पुरुहूतयामानि जीवा ज्योतिरसीमहि। मानो अज्ञाता वृजनादुराध्यो ओमासीवासो अवक्रमः। त्वया वयम् प्रवदस्वतीरपोति शूरतरामसि। श्वित्यम् च मा दक्षिणतस्तबद्धाधियम् जिन्वासो अभिप्रमन्दुः। उत्तिष्ठन् वोचे परिबर्हिषो नृयमे दूरादरीरवे वसिष्ठाः। दूरादिन्द्रमनयन्नासुतेन तिरो वै शान्तमधिपान्तमुग्रम्। आसद्युम्नस्य वायतस्य सोमात् सुतादिन्द्रो वृणीता वसिष्ठान्। एवेन्नुकम् सिन्धुमेभिस्तदा देवेन्नुकम् भेदमेभिर्जघान। एवेन्नुकम् दासराज्ञे सुधा सम्प्रापदिन्द्रो ब्रह्मणावो वसिष्ठाः। जुष्टीनरो ब्रह्मणावः पितॄणामक्षमव्ययन्न किलारिषाथ। यच्छक्वारीषु गृहारवेन्द्रे षट्ममदधातावसिष्ठाः। उद्याविवे कृष्णजो नाथिदासोदीधयर्दासराज्ञे वृतासाः। वसिष्ठस्यस्तु पद इन्द्रो अश्रो दुरुन्द्रुत्सुभ्यो अकृणोदु लोकम्। दण्डाजिवेद्गो अजनास आसन् परिच्छिन्नाभरता अर्भकासाः। अभरच पुरजेतावसिष्ठादितृत्सूनाम् विशो अप्रथन्त। त्रयः कृण्वन्ति भुवनेषु रेतस्तिस्रः प्रजा आर्या ज्योतिरद्राः। त्रयो धर्मादम् सदन्ते सर्वान्वितानो विदुर्वसिष्ठाः। सूर्यस्येव वक्षसो ज्योतिरेणाम् समुद्रस्येव महिमा गभीरः। वातस्येव प्रजगमनान्येन स्तोमो वसिष्ठा अन्वेतमेवः। तैन्यन्यम् हृदयस्य प्रकेतैः सहस्रावल्समभिसञ्चरन्ति। यमेन ततम् पारिधिम् वयम् दोत्सरसौपासे दुर्वसिष्ठाः। विद्युतो ज्योतिः परिसञ्जिहारम् मित्रावरुणाय तपश्यतान् त्वा। तत्ते जन्मोदैकम् वसिष्ठारस्यो यत्त्वा विष आजभार। उदासीमैत्रावरुणो वासिष्ठोर्वस्या ब्रह्मन्मनसोऽधीजातः। रत्सम् स्कन्दम् ब्रह्मणा देव्येन विश्वे देवाः पुष्कारे त्वा ददन्त। स प्रकेत उभयस्य प्रविद्वान् सहस्रदानबुधवासदानः। यमेन ततम् परिधिम् वायिष्यन्नत्सरसः परिजज्ञे वसिष्ठः। सदेह जाताभिषिता नमोभिः कुम्भे रेतस्य समानम्। ततो हमान उदीयाजमध्यात्ततो जातर्षीमाहुर्वसिष्ठम्। उक्थभृतम् सामभृतम् बिभर्तिग्रावाणमिभ्रत्प्रपदात्यग्रे। उपैरमाध्वम् सुमनस्य मानावो गच्छाति प्रदृतो वसिष्ठः। प्रशुक्रैतु देवी मनीषा अस्मत्सुरक्तो रसो न वाजी। पितुः पृथिव्याधिवो जनित्रम् शृण्वन्त्यापो अधक्षरन्तीः। आपस्थिरस्मै पिन्वन्तपृथ्वीर्वृत्रेषु रामं सनन्दपुराः। आधोष्वस्मै दधाता स्वानेन्द्रो न भद्रीहिरण्यबाहुः। अभिप्रस्थाता हेव यज्ञम् जाते भवत्मनाहिनोद। मना समत्सु हिनोत यज्ञम् दधात केतुम् जनाय वीरम्। उदस्य सुष्माद्भानुर्नार्तविभक्तिभारम् पृथिवीन भूम। वयामि देवान् अयादुरग्ने साधन् धृतेन धियम् दधामि। अभिवो देवीम् धियम् दधिध्वम् रवो देवत्रा वाचम् कृणुध्वम्। आचष्ट आसाम् पाथो नदीनाम् वरुण उग्रः सहस्रचक्षाः। राजा राष्ट्राणाम् पेशो नदीनामनुत्तमस्मै क्षत्रम् विश्वायु। अभिष्टो अस्मान् विश्वासु भिक्षज्यम् कृणोतम् येन दिज्यद्धिषामसेवायुयो नवेष्वग्रभस्तनूनाम्। अवीन्नो अग्निर्हव्यान्नमोभिः प्रेष्ठो अस्मा अधायिस्तोमाः। सयोर्देवेभिरपान्नपातम् सखायम् रध्वम् शिवो नो अस्तु। अब्जामुक्थैरहिङ्गणेशे बुद्धे नदीनाम् रजःसुषीरन्। मानो यद्बुद्ध्यो ऋषेधान्मा यज्ञो अस्य श्रीधृतायोः। उतलयेषु ऋषस्रवोधः प्रराजेयम् शब्दन्तो अर्यः। तपन्ति सत्रम् स्वा अन्नभूमा महासेनासो अमेरेणाम्। आयन्नः पत्नीर्गमन्त्यच्छात्पष्टासु पाणिर्दधातु वीरान्। प्रतीनस्तोमन्त्रष्टाजुषे तस्यादस्मे अरमनिर्वसूयुः। तानो राजन् राजिषाचो वसून्यारोदसी वरुणानि शृणोतु। वरूत्रीभिः सुसरणो नो अस्तु त्वष्टा सुतत्रो विदधातु राजाः। तन्नो राजः पर्वतास्तन्नापस्तद्राजिषाचोषधीरुतद्यौः। वनस्पतिभिः पृथिवी सजोषा उभे रोदसी परिपासतो नः। अनुतदुर्वीरोदसी जिगातामनुध्यक्षो वरुण इन्द्रसखा। अनुविश्वे मरुतो ये सहासो राजस्यामधरुणम् धियध्यै। तन्न इन्द्रो वरुणो मित्रो अग्निरापवोषधीर्वनिरोजुषन्त। सर्वम् श्याममरुतामुपस्थे यूयम् पादस्वस्तिभिः सदा नः। शन्न इन्द्राग्नी भवतामवोभिः इन्द्रावरुणा रातहव्या। समिन्द्रा सोमासु विराजशय्या शन्न इन्द्रा पूषणा वाजसातौ। शन्नो भगः अस्तु सन्नः पुरन्धिः सन्तु राजाः। सन्नः सत्यस्य सुयमस्य संसः सन्नो अर्यमापूरुजातो अस्तु। सन्नो जाता समुधत्ता नो अस्तु सन्नपुरुची भवतु स्वधाभिः। संरोदसी बृहती सन्नो अदृश्यन्नो देवानां सुभवानि सन्तु। सन्नो अग्निर्ज्योतिरनीको अस्तु सन्नो मित्रावरुणावश्विनासम्। सन्नः सुकृतां सुकृतानि सन्तु सन्नजिभिरो अधिवातुवाताः। सन्नाद्या वा पृथिवी पूर्वहूतौ समन्तरिक्षं दृशये नो अस्तु। सन्न ओषधीर्वनिनो भवन्तु सन्नो रजसस्पतिरस्तु जिष्णुः। सन्न इन्द्रो वसुभिर्देवो अस्तु समादित्येभिर्वरुणः सुशंसाः। सन्नो रुद्रो रुद्रेभिर्जलाढः सन्नस्त्वष्टाग्निभिरिह शृणोतु। सन्नः सोमो भवतु ब्रह्म सन्नः सन्नो ग्रावाणः समुसन्तु यज्ञाः। सन्नः स्वरूणां मितयो भवन्तु सन्नः प्रस्वासंवस्तु वेदिः। सन्नः सूर्यगुरुचक्षाभुजेतु सन्नस्ततस्रः प्रतिशो भवन्तु। सन्नः पर्वता ध्रुवयो भवन्तु सन्नः सिन्धवः समूसन्त्वापाः। सन्नो अदितिर्भवतु व्रतेभिः सन्नो भवन्तु मरुतः स्वर्गाः। सन्नो विष्णुः समो पुराणो अस्तु सन्नो भवित्रं संवस्तु वायुः। सन्नो देवस्य विधात्रायमानः सन्नो भवन्तुषसो विभातीः। सन्नः पर्जन्यो भवतु प्रजाभ्यः सन्नः क्षेत्रस्य पतिरस्तु शम्भुः। सन्नो देवा विश्वदेवा भवन्तु शं सरस्वती सह धीभिरस्तु। समाभिराजः समूरादिराजः सन्नो दिव्याः पार्थिवाः सन्नो अप्याः। सन्नः सत्यस्य पदयो भवन्तु सन्नो अर्वन्तः समूसन्तु गावाः। सन्न ऋभवः सुहृदः सुहस्ताः सन्नो भवन्तु पितरो हवेषु। सन्नो अजयेतपाद्देवो अस्तु सन्नो हिर्बुद्ध्या समुद्रः। सन्नो अपान्नपात्पेरुरस्तु सन्नः प्रश्निर्भवतु देवगोपा। आदित्या रुद्रावसवोजुषन्तेदं ब्रह्म क्रियमाणं नवीयः। शृण्वन्तु नो दिव्याः पार्थिवासो गोजाता उदये यज्ञियासः। ये देवानां यज्ञिया यज्ञियानां मनोर्यजत्रा अमृतारुदज्ञाः। तेनो नासन्तामुरुगायमद्ययूयं पाद स्वस्तिभिः सदा नः। प्रब्रह्मैरुसदनाधृतस्य विरश्मिभिः सदृशे सूर्योगाः। विशालो पृथिवी सहस्रपूर्वी पृथुप्रतीकमध्ये अग्निः। इमां वां मित्रावरुणासु वृत्तिमिषन्न कृण्वे असुरानवीयः। इनो वामन्यः पादवीरदब्धो जनं च मित्रो यतति ब्रुवाणः। आवादस्य ध्वजदोरन्त इत्यापीपयन्त धेनवो न सूदाः। महो दिवः सदने जायमानो चक्रदृढवः तस्मिन्नूधन्। गिराजयेताजिरजद्धरीक इन्द्रप्रिया सुरथा सूरधायु। प्रयो मन्युं निरीक्षतोऽभिनात्या सुक्रतुमर्यमणं न वृत्राम्। यजन्ते अस्य रक्ष्यं वयश्चरमस्विनः स्वर्गस्वधामन्। विवृक्षो पापधेर्भिस्तवानरो रुद्राय प्रेष्ठम्। आयत्साकम् यशसो वावशानाः सरस्वती सप्तथी सिन्धुमाता। याः सुष्मयन्त सुदुघाः सुधारा अभिस्वेन पयसा पीप्यानाः। उदत्येनो मरुतो मन्दसानाधियम् तोकम् च वाजिनो वन्तु। मानः परिख्यदक्षराचरन्त्यवीवृधन्यज्यन्ते रयिम्नाः। प्रवो महीमनमातिम् कृणध्वम् प्रभूषणम् विदध्या अन्नवीरम्। भगवम् धियो विकारम् नो अस्याः सातौ वाजम् रादिशाचम् पुरन्धिम्। अच्छायम् वो मरुतश्लोक ये त्वच्छा विष्णुम् निषिक्तवामबोधि। उद प्रजायै गृणते वयोधुर्यूयम् पादस्वस्तिभिः सदा नः। आपो वायुष्टो भगतस्तवध्यैरसो वाजारुभक्षणोऽमृक्तः। अभित्रिवृष्टैः स्वबालेषु सोमैर्मदेषु क्षिप्रामभिप्रणध्वम्। यूयम् रत्नम् भगवत्सु धत्तः स्वदृशारुभक्षणो अमृक्तम्। संयज्ञेषु स्वधावन्तः पिबध्वम् विनो राधांसि मतिभिर्दयध्वम्। उपोचिथैमघम् ज्येष्ठम् महो अर्भस्य वसूनो विभागे। भाते पूर्णा वसूनागभक्तेन सूनृता नियामदेव संव्या। त्वमिन्द्रस्त्वया सानुभुक्षा वाजो न साधुरस्तमे श्रुत्वा। वयम् नुते दास्वां सस्याम ब्रह्म गृह्णन्तो हरिभो वसिष्ठाः। सनीतादिप्रवतो दासुषे चिद्याभिर्विवेरो हर्यस्वधीभिः। वन्मानुते युज्याभिरूची फलान इन्द्रराज आदधस्येः। मादयादेव वेधसस्त्वन्नः कदा न इन्द्रवचसो बुबोधः। अस्त्रम् प्रात्याधियादयम् सुवीरम् वृक्षाणो अर्वाण्योहीतवाजी। अभियम् देवी निर्वीतिस्थितिसे रक्षन्त इन्द्रम् शरदः सुवृक्षाः। उपत्रिबन्धुर्जरदष्टिमेत्यस्ववे संयम् कृणवन्तमर्ताः। आनो राधाम् शरीरस्त्वध्या आरायो यन्तु पर्वतस्य रातौ। सदा नो दिव्यः पायुः सीदत्तु यूयम् पादस्वस्तिभिः सदा नः। उदश्य देवः स पिताय यामहिरण्ययी मम किं यामसि श्रेत्। नूनम् भगो हव्यो मानुषेभिर्वियो रत्ना पुरूपसुर्दधाति। उदुदिष्टसलिलश्रद्ध्या अस्य हिरण्यपाणे प्रभेदामृतस्य। यूर्वीम् पृथ्वीममतिम् सृजान आनृभ्यो मत्तभोजनम् सुवानः। अभिष्टुतस्य पिता देवो अस्तु यमाजिद्युस्येव सर्वो गृह्णन्ति। स नः सोमान्नमस्या अस्य नो धाद्विश्वेभिः पायुपायुभिर्निसूरीन्। अभियम् देव्यदीर्गृणादि सवन्देवस्य सवितर्जुषाणा। अभिसम्राजो वरुणो गृह्णन्त्यभिमित्रासो अर्यमासजोषाः। अभिये मिथो वरुणः सपन्ते रात्रिम् दिवो रातिराजः पृथिव्याः। अयर्बुद्ध्या उदरशृणोदवरोत्येकधेनुभिर्निपातु। अनुतन्नो जास्त्वधर्मम् श्रेष्ठरत्नम् देवस्य सवितुरीयानः। भगमुग्रोवासे जोगवीति भगमनुग्रो अध याति रत्नम्। सन्नो भवन्तु वाजिनो हवेषु देवताविदद्रवस्वर्गाः। जम्भयन्तो हिमृगम् रक्षांसि जनेभ्यस्तज्जूयवन्नमीवाः। वाजे वाजे मतवाजिनो नो धनेषु विप्रामृतारज्ञाः। अस्य मध्वः पिबतमादयध्वम् तृप्तायातपसिभिर्देवयानैः। ऊर्ध्वो अग्निः सुमतिम्बस्वो अस्येत् प्रतीतियोर्निर्देवतादिमेति। भेजाते अद्रीरथ्येव पन्थामृतम् होता नैषितो यजाति। प्रवावृजेतु प्रजाबर्हिरेषामा विश्वतीव पीडय्याते। विशामक्तोरुषसः पूर्वहूतौ वायुः पूषा स्वस्तये नियुत्वान्। ध्वजा अत्र वसवोरन्धदेवा पुरामन्तरिक्षे मर्जयन्त शुभ्राः। अर्वाक्पशमूरुज्रयः कृणुध्वाम् श्रोता दूतस्य जग्मुषो नो अस्य। ते हि यज्ञेषु यज्ञिया सभूमाः सधस्तम् विश्वे अभिसन्ति देवाः। ताम् अध्वरमुषतोरक्षयते वृष्टिभगम् नासत्यापुरन्धिम्। आग्नेयिरो दिव आपृथिव्या मित्रम् वहवरुणमिन्द्रमग्निम्। आर्यमनमदीतिम् विष्णुमेषाम् सरस्वती मरुतो मादयन्ताम्। करे हव्यम् मतिभिर्यज्ञियानाम् नक्षत्रमुम् मर्त्यानामसिन्वन्। धातारिमाविदस्यम् सदासाम् सक्षीमहीर्जेभिर्नुदेवैः। नूरोदसी अभिष्टु देवशिष्टैर्वा नो वरुणो मित्रो अग्निः। यच्छन्तु चन्द्रा उपमन्नो अर्कम् यूयम् पादस्वस्तिभिः सदा नः। सृष्टिर्विदत्सा आसमेतु दधीमहि तुराणाम्। यदद्य देवस्य पिता सुपातिश्यामास्य रत्निनो विभागे। मित्रस्तन्नो वरुणो रोदसी दद्युभक्तमिन्द्रो अर्यमा ददातु। दिनेष्टु देव्यदीतीरेग्नो वायुश्चयन्नी युवैते भगश्च। सेदुग्रो अस्तु मरुतस्य दृष्टीयम् मर्त्यम् मृगस्वा अवास। उदेमग्निः सरस्वती जुनन्ति नरस्य रायः पर्येतास्ति। अयम् हि नेता वरुणऋतस्य मित्रो राजा नो अर्यमा बोधुः। सुगमा देव्यदीतिर्नर्वाते नो अम्भो अतिवर्षन्नरिष्टान्। अस्य देवस्य मीनुषो भया विष्णोरेणस्य प्रभृते हविर्भिः। वीरेहि रुद्रो रुद्रियम् महित्वम् यासिष्टम् वर्तिरश्विना विरावत्। मात्रपूर्णन्नाघृणयिरस्योवरोत्रीयद्रादिशादस्तरासन्। मयो भुवो नो अर्वन्तो निपान्तु वृष्टिम् परिज्वावातो ददातु। नूरोदसी अभिष्टु देवशिष्टैर्वृता वा नो वरुणो मित्रो अग्निः। यच्छन्तु चन्द्रावुपमन्नो अर्कम् यूयम् पादस्वस्तिभिः सदा नः। प्रातरग्निम् प्रातरिन्द्रम् हवामहे प्रातर्मित्रावरुणा प्रातरश्विना। प्रातर्भगम् भूषणम् ब्रह्मणस्पतिम् प्रातः सोममुतरुद्रम् हुवेम। प्रातर्जितम् भगमुग्रम् हुवेम भयम् पुत्रमदितेर्यो विधर्ता। आध्रश्चिद्यम् मन्यमानस्तुरश्चिद्राजा चिद्यम् भगम् भक्षीत्याह। भगप्रणेतर्भगसत्यराधो भगे माम् धियमुदवाददन्नः। भगप्रणो जनयगोभिरश्वैर्भगप्रणृवन्तस्याम। उदेदानीम् भगवन्तस्यामोतः प्रापित्वभुतमध्ये अह्नाम्। उतोदीतामघवन् सूर्यस्य वयम् देवानाम् सुमतौ स्याम। भग एव भगवान् अस्तु देवास्तेन वयम् भगवन्तस्याम। तन्त्वा भग सर्वयुज्यो हवीति सनो भगपुरजेता भवेह। समध्वरायोषसो नमन्तदधिक्रावे वसुचये पदाय। अर्वाचीनम् वसुविदम् भगम् नो रथमिवाश्वावाजिन आवहन्तु। अश्वावतीर्गोमतीर्न उषासो वीरवतीः सदमुच्छन्तु भद्राः। घृतम् दुहाना विश्वतः प्रपीता यूयम् पात स्वस्तिभिः सदा नः। ब्रह्माणो अङ्गीरसो नक्षन्त प्रक्रम् धनुर्नाभन्यस्य वेदु। रथेन वपुरप्रुतो नवन्त युज्यातामद्री अध्वरस्य पेशाः। सुगस्ते अग्ने सनवित्तो अध्वा युक्ष्वासुते हरितो रोहितश्च। ये वासद्मन्नरुषावीरवाहो हुवे देवानाम् जनीमानि सप्तः। समूहो यज्ञम् महयम् नमोभिः प्रहोता मन्द्रोरीरिचमुपाके। यजस्व सुपर्वणीकदेवाना यज्ञियाः मरमादिम् प्रवृत्त्याः। यदा वीरस्य रेवतो दुरोणेस्यो नसीरतिथिराजिकेतत्। सुप्रीतो अग्निः सुधीतो तमासविषेदादिवार्यमियत्यै। इमन्नो अग्ने अध्वरम् दूढस्व मरुत्स्विन्द्रे यशसम् कृधीनः। आनक्ता बलिः सदतामुरासो सन्ता मित्रावरुणाय जेह। एवाग्निम् सहस्याम्रतिष्ठो राजस्कामो विश्वप्स्यस्य स्तौत्। इषम् रयम् पप्रथद्वाजमस्मे यूयम् पात स्वस्तिभिः सदा नः। प्रभो यज्ञेषु देवयन्तो अत्रम्यवानमोभिः पृथिवीषद्यैः। येषाम् ब्रह्माण्यसमानि विप्रा विष्वग्वियन्ति वनिनो न शाखाः। प्रयज्ञये दुहेत्वो न सप्तिरुद्यच्छध्वम् दमनसो घृताचीः। त्रिणीतबर्हिणध्वराय साधूर्ध्वासोजीम् श्रीदेवयोन्यस्तुः। आरुद्रासो न मातरम् बिभृत्राः सानौ देवासो बर्हिणः सदन्तु। आविश्वाचीविदध्यामनक्वग्ने मानो देवता तामृधस्वः। येषीषवन्तजोषमायजत्रा ऋतस्य धाराः सुदुघादुहानाः। ज्येष्ठम् वो अद्य महावसूनामागन्तनसमानसो यतिष्ठ। देवानो अग्ने विक्ष्वादसस्य त्वया वयम् सहसा बन्नास्राः। राजायुजासधमादो अरिष्टायूयम् पात स्वस्तिभिः सदा नः। विक्राम्बः प्रथममग्निम् समिद्धम् भगमूतये हुवे। इन्द्रम् विष्णुम् भूषणम् ब्रह्मणस्पतिमादित्याम् द्यावा पृथिवी अपस्वाः। विक्रामुनमसा बोधयन्त उदीराणा यज्ञमुपप्रयन्ताः। इलाम् देवीम् बर्हिषि साधयन्तोऽश्विना विप्राः सुभवाहुवेम। विक्रावानम् बुबुधानो अग्निमुपब्रुवभृशंसूर्यङ्गाम्। रत्नम्बंश्चतोर्वरुणस्य बभ्रुन्ते विश्वास्मद्दूरिताया आवयन्तु। धिक्रावा प्रथमो वाज्यर्वाग्रे रथानाम् भवति प्रजानन्। संविधानपुषसा सूर्येणादित्येभिर्वसुभिरङ्गीरोभिः। आनोदधिक्राः पथ्यामनकृतस्य पन्थामन्दे तमाहु शृणोतु नो दैव्यम् सद्धो अग्निः शृण्वन्तु विश्वे महिषा अमूराः। आदेवो जातु सविता सुरत्नोऽन्तरिक्षप्रावहमानो अश्वैः हस्ते दधानो नर्या पुरूणि निवेशयम् च प्रसुवम् च भूम उदस्य बाहू शिथिरा बृहन्ता हिरण्यजा दिवो अन्ताङ्गनष्टाम् नूनम् सो अस्य महिमा पानिष्टसूरस्तिरस्मा अनुरातपश्याम् सखा नो देवस्य पिता सह भासा विषद्वसूपतिर्वसूनि विश्रयमानो अमतीमुरूचीम् मत्तभोजनमधरासतेनः इमा गिरः सवितारम् सुजिह्वम् पूर्णगभस्तिमीरते सुपाणिम् चित्रम् वयो बृहदस्मे दधातु यूयम् पात स्वस्तिभिः सदा नः। इमा रुद्राय स्थिरधन्वने गिराः क्षिप्रेण मे देवाय सुधाम्ने अषाढाय सहमानाय वेधसे दिग्मायूधाय भरता शृणोतु नः। स हि क्षम्यस्य जन्मनः साम्राज्येन दिव्यस्य चेतति अवन्नवन्तीरुपनो दुरश्चरानभीवो रुद्रजासु नो भव। राधे दिद्युतव दृष्टा दिवस्परिक्षया चरधिपरिसावृणक्तुनः सहस्रम् ते स्वपिवातभेषजामानस्तोकेषु तनयेषु रीरिषः मानोऽवधीरुद्रमापरादामाते भूमप्रसीतौ हीलितस्य आनो भज बर्हिषि जीवशंसे यूयम् पात स्वस्तिभिः सदा नः। आपोऽयम् वः प्रथमम् देवयम् च इन्द्रपानमूर्मिमकृण्वतेनः तम्बो वयम् शुचिमरिप्रमद्यघृतपृषम् मधुमन्तम् वनेम तमूर्मिमापो मधुमत्तमम् गोपान्नपादवत्वा सुहेमा यस्मिन्निन्द्रो वसुभिर्मादया ते तमस्यामदेवयन्तो गो अद्य शतपवित्रा स्वधया मदन्तीर्देवीर्देवानामपि यन्ति पाथाः ता इन्द्रस्य नमीनन्ति व्रतानि सिन्धुभ्यो हव्यम् घृतवज्जुहोत याः सूर्यो रश्मिभिरादतानयाभ्य इन्द्रो अरदद्धातुमूर्मिम् ये सिन्धवो वरीवो धातमानो यूयम् पात स्वस्तिभिः सदा नः। ऋभुक्षणो वाजामादयध्वमस्मेन रोमघवानः सुतस्य आहोर्वाजक्रतवो न जाताम् विभोरधन्नर्यम् वर्तयन्तु ऋभुर्ऋभुभिरभिवस्यामविभो विभुभिः शवसाशवांसि वाजो अस्मान् वाजसातामिन्द्रेण युजातरुषेम वृत्रम् ते सिद्धिपूर्वीरभिसन्ति शासा विश्वान् कन्यभूभरतादिवन्वन् इन्द्रो विभ्वान् विभुक्षावाजो अन्यः शत्रोर्मिधत्याग्रेण नूदेवासो वरीवः कर्तनानो भूतनो विश्वेव सेतजोषाः नमस्मे इषम् रसमोदधीरम् यूयम् पात स्वस्तिभिः सदा नः। समुद्रज्येष्ठाः सलिलस्य मध्यात् पुनानायन्त्यनी विशमानाः इन्द्रो या भद्रीवृषभोरराधरावो देवीरिहमामवन्तु। स्रवन्ति खनित्रीमा उत स्वयं समुद्रार्थायास्तुतायः पावकास्तापो देवीरिहमामवन्तु यासाम् राजा वरुणो याति मध्ये अपश्यञ्जनानाम् मधुस्तुतस्तुतयो याः पावकास्तापो देवीरिहमामवन्तु यासु राजा वरुणो यासु सोमो विश्वे देवायासूर्जम् वदन्ति वैश्वानरो यास्वग्निप्रविष्टस्तापो देवीरिहमामवन्तु। आमाम् मित्रावरुणेह रक्षतम् कुलाययद्विश्वजन्मानागन् जगावन्दुदृशीकम् तिरोदधे माम् मध्ये नरपसाविदत्सरोः यद्विजामन्परोषिमन्दनम् भुवदक्षीवन्तौ परिगुल्फौ च देहत् अग्निष्टच्छोदन्नपाबाधरामितो माम् मध्ये नरपसाविदत्सरोः यच्छल्मलौ भवधियम् नदीषु यदोषधीभ्यः परिजायते विषम् विश्वे देवानिर्गस्तत्सुवन्तु माम् मध्ये नरपदाविदत्सरोः याः प्रवतो निपदा उद्वदा उधन्वतीरनुदकाश्च याः ता अस्मभ्यम् वयसा पिन्वमानाः शिवा देवीरशिपदा भवन्तु सर्वा नद्यो असिमिता भवन्तु। आदित्यानामवसानूतनेन सक्षेमहि सर्वनासन्तमेन अनागास्ते आदित्ये दुरास इमम् यज्ञम् दधतु श्रोषमाणाः आदित्यासो अतिधर्मानयन्ताम् मित्रो अर्यमावरुणो रजिष्ठाः अस्माकम् सन्तु भुवनस्य गोपाः पिबन्तु सोममवासेनो अद्य आदित्या विश्वे मरुतश्च विश्वे देवाश्च विश्व ऋभवश्च विश्वे इन्द्रो अग्निरश्विना दुष्टुवाना यूयम् पात स्वस्तिभिः सदा नः। आदित्यासो अदीतयस्यामूर्धे भद्रावसमो मध्यत्रा सनेम मित्रावरुणासनम् तो भवे मद्या वा पृथिवी भवन्तः मित्रस्तन्नो वरुणो मामहन्त शर्मतोकायतनराय गोपाः मा वो भुजे मान्यजातमेनो मा तत्कर्म वसवो यच्च यद्वे रण्यवोऽङ्गीरसो नक्षन्तरत्नम् देवस्य सविद्रीयानाः पिता सतन्नो महान्यजत्रो विश्वे देवाः समानसो जुषन्त। तद्या वा यज्ञैः पृथिवी नमोभिः सबाधजीवे बृहतीयजत्रे ते सिद्धिपूर्वे कवयो गृणन्तः पुरो महीरधिरे देवपुत्रे प्रपूर्वजे पितरानव्यसीभिर्गेर्भिर्गृणध्वम् सदनेदस्य आनोद्या वा पृथिवी दैव्येन जनेन जातम् महिमाम् वरूथम् उतो हि वाम् रत्नभेदानि सन्ति भ्रूणित्या वा पृथिवी सुदासे अस्मे धत्तं यदसदस्पृधो यूयम् पात स्वस्तिभिः सदा नः। वास्तोष्पते प्रतिजानीत्यस्मान् स्वाभेदो अनमीवो भवानः यत्त्वेमहे प्रतितन्नो जुषस्वतन्नो भवद्विपदे सञ्चतुष्पदे। वास्तोष्पते प्रतरणो नयेधिगयस्पानो गोभिरस्वेभिरिन्दो अजरासस्ते सख्ये स्यामभिदेव पुत्रान् प्रतिनो जुषस्व। वास्तोष्पते शक्मया संसराधे रक्षीमहि रण्वया गातुमत्या पाहि क्षेमभूतयोगे वरं नो यूयं पात स्वस्तिभिः सदा नः। अभिभावास्तोष्पते विश्वारूपाण्याविशन् सखासुसेव येधिनः यदर्जुनसारमे यततः पीशङ्गयच्छसे दीवभ्राजन्तरिष्टय उपस्रग्वेषु वत्सतो निषुस्वप सेनं रायसारमे यतस्करं वा पुनः स्तोत्रेनिन्द्रस्य राजसिमस्मान् दुच्छुनायसे निषुस्वप त्वं सूकरस्य दद्रीतव दर्दर्तु सूकरः स्तोत्रेनिन्द्रस्य राजसिमस्मान् दुच्छुनायसे निषुस्वप सस्तु माता सस्तु पिता सस्तु श्वासस्तु विश्वतीः सन्तु सर्वे ज्ञातयस्तस्वयमभितो जनाः यास्तेजस्य जनादियस्य पश्यति नो जनाः तेषां संहन्मो अक्षाणि यथेदं हर्म्यं तथा सहस्रशृङ्गो वृषभो यस्य मुद्रादुताचरत् तेनासहस्येन भयं यजनान् स्वापयामसि प्रोष्ठे सजा बह्वे सजा नारीर्यास्तल्पसीवरीः श्रियोजाः पुण्यगन्धास्ताः सर्वाः स्वापयामसि।